श्री ऋणमोचन मंगलस्तोत्रम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां
मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मवरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मवरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय।
ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि सकृविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि सकृविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं
मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल, त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं, महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मवरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल, त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं, महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मवरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः।
वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः। अङ्गारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः
स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मवरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भवो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि
त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा।